द्वादश ज्योतिर्लिंग स्तोत्रम्। ॐ सौराष्ट्रदेशे विशदेरितं मे ज्योतिर्मयं चन्द्रकलावतंसं भक्तिप्रदानाय कृपावतीर्णं तं सोमनाथं शरणं प्रपद्ये। तं सोमनाथं शरणं प्रपद्ये। श्रीशैलशृङ्गे विबुधादिसङ्गे तुलाद्रितुङ्गे पिमुदा वसन्तम् तम् अर्जुनं मल्लिकपूर्वमेकं नमामि संसारसमुद्रसेतुं। नमामि संसारसमुद्रसेतुम्। अवन्तिकायां विहितावतारं मुक्तिप्रदानाय च सज्जनानाम् अकालमृत्यो परिरक्षणार्थं वन्दे महाकालमहासुरेशं। वन्दे महाकालमहासुरेशम्। कावेरिका नर्मदयोः पवित्रे समागमे सज्जनतारणायं सदैव मान्धा त्रिपुरे वसन्तम् ओंकारमीशं शिवमेकमीडे। ओंकारमीशं शिवमेकमीडे। पूर्वोत्तरे प्रज्वलिका निधाने सदा वसन्तं गिरिजासमेतं सुरासुराराधितपादपद्यं श्रीवैद्यनाथं तमहं नमामि। श्रीवैद्यनाथं तमहं नमामि। याम्ये सदङ्गे नगरे तिरम्ये विभूतिशाङ्गं विविधैश्च भोगे सद्भक्तिमुक्तिप्रदमीशमेकं श्रीनागनाथं शरणं प्रपद्ये। श्रीनागनाथं शरणं प्रपद्ये। महाद्रिपार्श्वे च तटे रमन्तं सम्पूज्यमानं सततं मुनीन्द्रे। सम्पूज्यमानं सततं मुनीन्द्रे। सुरासुरैर्यक्षमहोरगाढे केदारमीशं शिवमेकमीडे। केदारमीशं शिवमेकमीडे। सह्याद्रिशीर्षे विमले वसन्तं गोदावरीतीरपवित्रदेशे यदर्शनात् पातकमासुनाशं प्रयाति तन्त्रम्बकमीशमीडे। प्रयाति तन्त्रम्बकमीशमीडे। सुताम्रपर्णी
जलराशियोगे निबध्य सेतुं विशिखैरसंख्ये श्रीरामचन्द्रेण समर्पितं तं रामेश्वराख्यं नियतं नमामि रामेश्वराख्यं नियतं नमामि यं डाकिनी साकिनिका समाजे निषेव्यमाणं पिसितासनैश्च सदैव भीमाद्रिपदप्रसीदं तं शङ्करं भक्तहितं नमामि तं शङ्करं भक्तहितं नमामि सानन्दमानन्दवने वसन्तं आनन्दकन्दं हतपापवृन्दं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये श्रीविश्वनाथं शरणं प्रपद्ये इलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरेण्यं वन्दे महोदारतरास्वभावं विश्वेश्वराख्यं शरणं प्रपद्ये विश्वेश्वराभ्यं शरणं प्रपद्ये ज्योतिर्मयं द्वादशलिङ्गकानां शिवात्मनां प्रोक्तमिदं क्रमेण स्तोत्रं पठित्वा मनुजोक्तिभक्त्या फलं तदालोक्य निजं भजेच्च फलं तदालोक्य निजं भजेच्च। इति श्री द्वादश ज्योतिर्लिंग स्तोत्रं संपूर्णम्।